स्विनावधीतमस्तु मा विद्विषावहै। ओम भवानी शंकर वंदे श्रद्धा विश्वास रूपिणो याभ्यां विना न पश्यन्ति सिद्धाः स्वान्तः स्थमीश्वरम् सिद्धाः स्वान्तस्थमीश्वरम्। नमस्कारः प्रियांसः छात्राः, विवेकिनः श्रोतारः। अद्य वयम् आचार्यचाणक्येन रचितस्य राजनीतिसमुच्चय इति ग्रन्थस्य द्वितीय अध्यायस्य तृतीयं श्लोकं पठिष्यामः। अत्र अस्मिन् श्लोके आचार्यचाणक्यः स्वर्ग विषये सम्यक् रूपेण निगदितवान् अस्ति। वयं प्रायः चर्चां कुर्मः, स्वर्गः अन्यत्र एव विद्यते, परन्तु आचार्यचाणक्यदृष्ट्या स्वर्गः कः अस्ति, स्वर्गः अस्मिन् लोके एव अस्ति, न तु परत्र अस्ति स्वर्गः। परन्तु तस्य कृते काश्चन वार्ताः सन्ति, याः अधिकृत्य एव यदि जनाः जीवन्ति, यदि जनाः आचरणं कुर्वन्ति, या जनानां जीवने तादृश्यः स्थितयः दृश्यन्ते, निश्चयेनैव तेषां पृथिव्यां वासः एव साक्षात् स्वर्गे वासः भवति। एतादृशं भावं नीत्वा इदानीम् आचार्यचाणक्यः किं कथयति भवन्तः शृण्वन्तु। यस्य पुत्रो वशीभूतो भार्या छन्दानुगामिनी विभवे यस्य सन्तुष्टस्तस्य स्वर्ग इहैव तस्य स्वर्ग इहैव हि। तो यस्य पुत्रो वशीभूतो भार्या छन्दानुगामिनी विभवे यस्य सन्तुष्टस्तस्य स्वर्ग इहैव हि। पश्यन्तु, प्रथमं तावत् अस्माभिः द्रष्टव्यानि कानि सन्ति संयुक्तानि पदानि। तावत् पुत्रो वशीभूतो, पुत्रः वशीभूतः, पुत्रो वशीभूतो भार्या छन्दानुगामिनी। अत्र पुत्रो पुत्रः, वशीभूतो वशीभूतः, पुनश्च छन्दानुगामिनी इत्यत्र संधि वर्तते, पुनः समासे संधि अस्ति। यस्य यः च सन्तुष्टस्तस्य सन्तुष्टः तस्य स्वर्ग इहैव स्वर्गः इह एव स्वर्ग इहैव स्वर्गः इह एव। एवं सन्ति अत्र संयुक्तानि पदानि। पुनश्च वयम् अस्य श्लोकस्य अन्वयं कुर्मः। पश्यन्तु, यस्य पुत्रः वशीभूतः, यस्य भार्या छन्दानुगामिनी, यः विभवे यः च विभवे सन्तुष्टः, यः विभवे सन्तुष्टः च तस्य स्वर्गः इह तस्य स्वर्गः हि इह एव। हि इति पदस्य प्रयोगः पादपूर्ते कृतः अस्ति, अतः हि शब्दस्य अर्थः निश्चयार्थे भवति, परन्तु एव इति पदस्य प्रयोगः पूर्वं सञ्जातः अस्ति। एतदर्थमेव हि इत्यस्य प्रासंगिकता तादृशी न दृश्यते, अतः तस्य स्वर्गः इह एव अस्ति। एवम् अस्माभिः अन्वयः विधास्यते। अत्र क्रियायाः अत्र स्थितिः नैवास्ति, अतः अस्ति इति इत्यस्याः क्रियायाः समारः
समाहारः अस्माभिः अस्मिन् स्थले करिष्यति। पश्यन्तु अत्र कानि सन्ति समस्तानि पदानि। समस्तानि पदानि कानि सन्ति? छन्दानुगामिनि। छन्दानुगामिनि इत्यत्र समस्तपदं तत्र छन्दसा अनुगमनं छन्दसा अनुगच्छति इति छन्दानुगामिनि। पूर्वपद उपपद समासः अस्मिन् श्लोके विद्यते। उपपद समासः अस्मिन् श्लोके अस्ति छन्दानुगामिनि। पुनश्च पश्यामः अत्र समागतानां पदानां कः परिचयः। पश्यन्तु यस्य यत् सर्वनाम शब्दः यत् सर्वनाम शब्दः विद्यते तस्य पुल्लिङ्गे षष्ठी विभक्तौ एकवचने भवति यस्य। पुनश्च पुत्रः पुत्र अजन्त अकारान्त पुल्लिङ्ग शब्दः तस्य प्रथमा विभक्तौ एकवचने एव एतद् रूपमस्ति। वशीभूतः वशीभूतः इत्यत्र अजन्त अकारान्त पुल्लिङ्ग शब्दः प्रथमा विभक्ति एकवचनं विद्यते यस्मिन्। पुनश्च भार्या अजन्त आकारान्त स्त्रीलिङ्ग शब्दः अस्मिन् पदे अस्ति प्रथमा विभक्ति एकवचनं। पुनश्च छन्दानुगामिनि इत्यत्र पश्यन्तु प्रथमा विभक्तिः एकवचनं विद्यते। तत्र अजन्त ईकारान्त स्त्रीलिङ्ग शब्दः अयं विद्यते। अस्मिन् पदे अस्ति प्रथमा विभक्तिः एकवचनं। पुनश्च पश्यन्तु विभवे विभवे इत्यत्र अजन्त अकारान्त पुल्लिङ्ग शब्दः अस्मिन् पदे अस्ति सप्तमी विभक्तिः एकवचनं। यः यस् सर्वनाम शब्दः पुल्लिङ्गे प्रथमा विभक्तौ एकवचने भवति यः। सन्तुष्टः अत्र अजन्त अकारान्त पुल्लिङ्ग शब्दः अस्मिन् पदे अस्ति प्रथमा विभक्ति एकवचनं। सम उपसर्ग पूर्वक तुष् तुष्टौ इत्यस्मात् धातोक्ता प्रत्ययकृते सति संपद्यते इदं पदं तर्हि प्रथमा विभक्तौ एकवचने भवति सन्तुष्टः। तस्य तस्य इत्यत्र कः परिचयः? तत्र तत् सर्वनाम शब्दः पुल्लिङ्गे षष्ठी विभक्तौ एकवचने भवति स्वर्ग। तस्य स्वर्ग अजन्त अकारान्त पुल्लिङ्ग शब्दः प्रथमा विभक्तौ एकवचने भवति स्वर्गः। इह इति अव्ययम् एव इति अव्ययं वर्तते। हि इति अव्ययम् अस्ति। अतः अत्र समागतानां पदानां कः परिचयः इति अस्माभिः अवगतम् अस्मिन् स्थले। पश्यन्तु अस्य श्लोकस्य का व्याख्या अस्ति एकवारं वयं पश्यामः। यस्य जनस्य पुत्रः सुतः वशीभूतः आक्रान्तः। यस्य जनस्य यस्य नरस्य पुत्रः सुतः वशीभूतः आज्ञानुगामी वशीभूतः आज्ञानुगामी। यस्य भार्या यस्य नरस्य भार्या धर्मपत्नी छन्दानुगामिनी इच्छानुगामिनी। यः जनः विभवे संपत्तौ धने च सन्तुष्टः परितुष्टः प्रसन्नः च तस्य जनस्य स्वर्गः नाकं सुरलोकः इह पृथिव्याम् एव अस्ति। इह पृथिव्याम् एव अस्ति एवं विषयः विद्यते। भवन्तः दृष्टवन्तः अत्र शाब्दिकी व्याख्या समागतानां पदानां शाब्दिकी का व्याख्या अस्ति शब्दान्विता व्याख्या का वर्तते इति भवद्भिः दृष्टा इयं व्याख्या।
पश्यन्तु कः सरलार्थः इदानीम् अस्माभिः दृक्ष्यते। अत्र आचार्यचाणक्यः कथयति यस्य नरस्य पुत्रः तस्य वशे अस्ति, तस्य आज्ञायाः अनुपालनं करोति। यस्य जनस्य स्त्री तस्य इच्छया एव अनुसारेण, तस्य आदेशानुसारेण एव अनुगच्छति, चलति। यः जनः स्वकीये धने प्रसन्नः अस्ति, निश्चयेन तस्य पृथिव्यां वसतः जनस्य, तस्य पृथिव्यां वसतः जनस्य स्वर्गः, सुरलोकः, स्वर्गः पृथिव्यामेव स्वर्गः विद्यते, न तु अन्यत्र कुत्रापि स्वर्गः भवति। लोके अस्मिन्नेव स्वर्गः विद्यते, पृथिव्यामेव स्वर्गः, न तु पृथक् कश्चन लोकः अस्ति स्वर्गः। स्वर्गः भवितुमर्हति कश्चित् अन्यः, परन्तु स्वर्गे पृथिव्यामपि स्वर्गः भवितुं शक्नोति। यथा यदा या यत्र एते स्थितयः मनुष्यस्य जीवने भवन्ति, दृश्यन्ते। आचार्य चाणक्यः अतीव दूरदृष्टा वर्तते, व्यवहारिक ज्ञान संपन्नः विद्यते, लौकिक व्यवहार प्रवर्तकः विद्यते। तादृशः अयं विद्वान् अस्ति। कः? आचार्य चाणक्यः। सः इदानीं कथयति, जनाः वस्तुतः कथयन्ति स्वर्गः अन्यत्र विद्यते, अयं तु पृथ्वीलोकः, स्वर्गलोकः तत्र भिन्नः एव। यत्र असुराः वसन्ति, यत्र सर्वविधानि सौख्यानि विद्यन्ते, यत्र जनाः गत्वा किं विविधानि सौख्यानि अनुभवन्ति, बहूनि सुखानि लभन्ते, तेषां जीवने कष्टानि न समापतन्ति, न गच्छन्ति। तादृशः कश्चन विशिष्टः लोकः भवति स्वर्गः। परन्तु आचार्य चाणक्यः कथयति, नास्ति भो, अस्मिन् लोके अपि स्वर्गः भवति। यस्मिन् लोके वयं वसामः, पृथिव्यां लोके वयं वसामः, अयं लोकः एव स्वर्गलोकः विद्यते। यदा पश्यन्तु, यः नरः, यस्य नरस्य पुत्रः सुतः कथं भूतः वर्तते, तस्य आज्ञाम् अनुपालयति, तस्य आदेशानुसारेण सन्नद्धः भवति किमपि कार्यं कर्तुं। तादृशः एव जनः किं भवति, तादृशः जनः एव साक्षात् स्वर्गे अस्ति, एवं चिन्तयतु। यस्य जनस्य पुत्रः तस्य आदेशं न अनुपालयति, निश्चयेन तस्य परिवारे अतीव खिन्नता भवति, परिवारः संकटपतितः भवति, परिवारे समृद्धिः न भवति, सर्वत्र कलहं प्रसरति। अतः यस्य जनस्य पुत्रः विपरीतगामी भवति, निश्चयेन तस्य परिवारः विकीर्णः, शान्ति समृद्धिच्युतः भवति। अतः आत्मो वै जायते पुत्रः, पुत्रस्य स्थानं महद् विद्यते अस्माकं समाजे। पुत्रः एव किं करोति, वंशं प्रवर्तयति, कुलं प्रवर्तयति, कुलम् अग्रे सारयति। एतदर्थमेव पुत्रस्य महद् स्थानं विद्यते। परन्तु यदि तद् पुत्रस्य गणना रत्नेषु क्रियते, पुत्ररत्नम् अस्माभिः उच्यते, परन्तु पुत्ररत्नं तद् पुत्ररत्नं यदि किं भवति, विपरीतगामी भवति, निश्चयेन तस्य पितुः जीवने क्लेशः, तस्य पितुः जीवने कष्टं प्रसरति सर्वत्र। तो एवं विद्यते यत् यस्य जनस्य जीवने तस्य पुत्रः तस्य आज्ञानुपालने भवति, आज्ञाम् अनुपालयति, सः वसतः पृथिव्यां
तस्य जनस्य किम यैव स्वर्गलोकः विद्यते। पुनश्च भार्या छन्दानुगामिनी, पश्यन्तु भार्या यदि नरस्य इच्छानुगामिनी भवति, इच्छायाः अनुकूलं चलति भार्या धर्मपत्नी, निश्चयेन तस्मिन् परिवारे सुखं शान्तिः समृद्धिः च आगच्छति। यदि भार्या पत्युः विपरीत दिशायां चलति तर्हि तद् परिवारः वास्तविकरूपेण किं भवति? सुखं शान्तिं समृद्धिं च नानुभवन्ति, तस्य नानुभवति। कारणं किमस्ति? कारणम् एवं विद्यते, परिवारे सामञ्जस्य अभावः भवति। पतिः किमपि कथयति, भार्या किमपि कथयति, पुनश्च द्वयोः साम्यं यदा न भवति तदा परिवारस्य स्थितिः सम्यक् रूपेण किं भवति? अग्रे न सरति। परिणामः परिवारे कलहः, परिवारे असमृद्धि, परिवारे किं घृणा, परिवारे दरिद्रता तत्र समापतन्ति। तो एवं आशयः वर्तते, यस्य जनस्य स्त्री तस्य जनस्य इच्छानुगामिनी भवति, निश्चयेन तस्य जीवने सौख्यमेव भवति, तस्य जीवने समृद्धिः भवति। पृथिव्यां वस्तुतः तस्य जनः एव स्वर्गः पृथिव्यामेव भवति। और यस्य जनस्य भार्या छन्दानुगामिनी न भवति, चिन्तयन्तु तेषां जीवने कीदृशी स्थितिः भवति। भवन्तः सर्वे समाजे अपि द्रष्टुं शक्नुवन्ति, समाजे बहुविधाः तादृशाः जनाः सन्ति ये परिवारकलहेन अतीव असन्तुष्टाः, किं प्रमत्ताः भवन्ति, परिवारं त्यजन्ति, क्वचित् आत्महत्या इत्यादयः विकृतकार्याणि भवन्ति। एवं च तादृशः प्रभावः पुत्रेषु अपि भवति। अतः यदि धर्मपत्नी या पत्नी पत्युः इच्छानुगामिनी भवति तो निश्चयेन किं भवति? तेषां जीवने सुखं समृद्धिः शान्तिः आगच्छति। स्वर्गः पृथ्वी एव स्वर्गः भवति। परन्तु येषां किं भवति? येषां पार्श्वे सर्वं वर्तते, धनमस्ति, सर्वम् अस्ति, सर्वे पदार्थाः सन्ति, परन्तु पुत्रः तस्य आज्ञां न पालयति, भार्या तस्य शिक्षया न अनुसरति, निश्चयेन सर्वे पदार्थाः कथं भूताः भविष्यन्ति? अभूत्वापि भूत्वापि अभूत्वा इव प्रतिभाष्यन्ति। एवम् आशयः विद्यते अत्र। पश्यन्तु विभवे यस्य सन्तुष्टः, पश्यन्तु लक्ष्म्याः तृष्णा अतीव अधिका भवति। विभवे यस्य सन्तुष्टः, आशयः कः वर्तते? धनं प्रति कश्चित् अपि अस्मिन् संसारे संपूर्ण सन्तुष्टः न सञ्जातः। धनं कियदपि मिलेत्, धनं वयं कियदपि प्राप्नुमः, निश्चयेन तेन धनेन वयं सन्तुष्टाः न भविष्यामः। अतः तृष्णा अस्माकं किं न भवति? प्रशमिता न भवति। परन्तु यः जनः यद् किमपि अर्जयति तस्मिन्नेव यदि सः सन्तुष्टः भवति, तस्मिन्नेव सन्तुष्टः भवति, तस्मिन्नेव प्रसन्नः भूत्वा परिवारस्य पालनं पोषणं च करोति, निश्चयेन सः पृथिव्यां वसन्नपि स्वर्गे एव भवति। कारणं किमस्ति? यतोहि धनं तु अस्माकं पार्श्वे अस्ति, परन्तु धनस्य पिपाशा इतोपि अस्ति। तर्हि पिपाशायां वयं किं कुर्मः? वयं परिवारस्य, वयं स्वशरीरस्य, वयं स्वसमाजस्य हानिं कुर्मः। यतोहि कारणं किं विद्यते अस्य? पश्यन्तु, वर्तमाने आर्थिक युगः
प्रचलति सम्प्रति। परिवार संचालनाय इदानीं पत्नी पतिः च मिलित्वा कार्यं कुर्तः। पश्यन्तु, केचित् तादृशाः अपि परिवाराः सन्ति येषु केवलम् एकस्य जनस्य अर्जनात्, एकेन जनेन वित्तोपार्जनात् एव किं गृहस्थकार्यं चलितुं शक्नोति, परन्तु उभौ मिलित्वा एव तत्र कार्यं कुर्तः केवलं तृष्णायाः, केवलं धनसञ्चयार्थं, न केवलम् आवश्यकतापूर्ते एव, केवलं धननिधि भवेत् अस्माकं पार्श्वे, एतदर्थं कार्यं कुरुतः पतिपत्नी। परिणामः किं भवति? पुत्रः जायते, पुत्रस्य पालनं सम्यक् न भवति। मातुः प्रेम, पितुः प्रेम यदि पुत्रः न प्राप्नोति, तथा एव सः विकृतमानसिकः भवति, तस्य जीवनं विकृतं भवति। सः कदाचित् किं भवति? क्रूरः भवति, कदाचित् चौरः भवति, कदाचित् आतङ्कवादी अपि भवितुं शक्नोति। यतोहि मातुः पितुः प्रेम तेन यदि न लभ्यते चेत् तर्हि तस्य जीवने किमपि विशिष्टा हानिः भवितुं शक्नोति। परिणामः भवति अग्रे गत्वा सः पुत्रः किं करोति? मातापितृभ्याम् अर्जितं वित्तमेव नाशयति। तो तैः ताभ्याम् अर्जितं धनं स्वयमेव नष्टं भवति, यतोहि पुत्रः कुपुत्रः सञ्जायते। अतः परिवारे अपि यद् धनम् अस्माभिः अर्ज्यते तस्मिन्नेव यदि सप्रसन्नः भूत्वा, प्रसन्नो भूत्वा यदि वयं किं कुर्मः, यदि जीवनं यापयामः, तर्हि तेन धनेन अस्माभिः सुखं शान्तिं च लक्ष्यते। धनस्य किं प्रयोजनं? सुखलब्धये। येन धनेन सुखं न प्राप्यते, येन धनेन असन्तुष्टिः आगच्छति, निश्चयेन तद्धनं धनं न एव, तत्तु विषमेव। एवम् आशयः विद्यते। पश्यन्तु, येन पुत्रेण किं भवति? अस्माकं मनसि प्रसन्नता न आगच्छति, तेन पुत्रेण किं प्रयोजनं? यया भार्या अस्माकं जीवने किं सुखं न आगच्छति, अस्माकं जीवनं समृद्धिमयं न भवति, तर्हि तया भार्या किं प्रयोजनम्? अतः येन पुत्रेण अस्माकं मनसि प्रसन्नता समागच्छति, तदेव पुत्रः। यत्र सः वसति सः एव स्वर्गः। या भार्या पत्युः इच्छानुगामिनी भवति, निश्चयेन स तद् स्थानमेव स्वर्गः। सः पृथिवी भवेत् वा स्वर्गः। पुनश्च यः जनः यत्किमपि अर्जयति तस्मिन् स्वात्मनः तस्मिन् सन्तुष्टो भूत्वा किं करोति? जीवनं यापनं करोति, निश्चयेन तस्मिन् तद् स्थानमेव स्वर्गः। अत्र आशयः वर्तते सन्तुष्टः। सन्तुष्टस्य अत्र आशयः कदापि एतद् न भवति यत् किमपि अर्जितं तदेव एवं पर्याप्तम् अस्ति, पुनः अग्रे किमपि न करणीयं। प्रयासः अस्माभिः विधेयः, परन्तु यत् लब्धं तेन एव अस्माकं प्रसन्नता स्यात्, तेन एव अस्माभिः सुखं किं क्रियते? सुखम् अनुभविष्यते। तदा एव तेन धनेन एव अस्माकं जीवनं सुखमेव। नरकस्वर्गयोः कः भेदः? अस्माभिः एकमेव दुख सुख योः दृष्ट्या एव भेदः अस्माभिः क्रियते। स्वर्गे सुखं, नरके दुःखं। तो यदि पृथिव्यामपि वयं बहूनि कष्टानि कृत्वा, बहूनि कष्टानि किं सोढ्वा यदि जीवनं वयं यापयामः, तत्रैव पृथ्वी अपि एव नरकः। यदि स्वर्गेऽपि कष्टं भवति चेत् तर्हि किं? तदेपि नरकः। अतः पृथिव्यामपि स्वर्गः एव, यथा एतानि त्रीणि एव सन्ति। अस्तु, अब मैं इसका हिंदी में इसका भावार्थ बता देता हूँ आप सभी को। बहुत ही सुंदर श्लोक है और बहुत ही अच्छा श्लोक है। एक परिवार को व्यवस्थित करने के लिए, एक परिवार को सुख शांति और समृद्धि की ओर ले जाने के लिए यह एक बहुत ही
सुंदर और व्यवहार परक श्लोक है। आचार्य चाणक्य कहते हैं कि हम मनुष्य जीवन में किसकी ज्यादा अभिलाषा करते हैं, वो है सुख। और ये सुख के कारण ही हम स्वर्ग और नरक में भेद करते हैं। हमारे जीवन में जब बहुत अच्छी चीजें होने लगती हैं तो हम उसे स्वर्ग का नाम दे देते हैं, और यदि हम अनेक प्रकार की विपत्तियों और कष्टों को सहते हुए जीवन यापन करते हैं तो उस जीवन को हम नरक की संज्ञा दे देते हैं। तो इससे स्पष्ट होता है कि सुख और दुख के कारण ही नरक और स्वर्ग का भेद होता है। परंतु मनुष्य यदि पृथ्वी में रहता हुआ वह इन तीन बिंदुओं के साथ यदि जीवन यापन करता है तो निसंदेह वो पृथ्वी में भी स्वर्ग का आभास करता है। देख सकते हैं आप, पहली पंक्ति में आचार्य चाणक्य ने कहा है कि ऐसा व्यक्ति जिस व्यक्ति का पुत्र उसके वश में हो, उसके आदेश का अनुपालन करे, तो वह व्यक्ति बहुत ही भाग्यशाली व्यक्ति होता है और वह उसका पृथ्वी में रहना स्वर्ग के समान है। दूसरी वार्ता उन्होंने इस प्रकार की कि ऐसा व्यक्ति जिस व्यक्ति की जिस व्यक्ति की जो धर्म पत्नी है, वो धर्म पत्नी उसके इच्छानुकूल चलने वाली है, उसकी वार्ता उसकी आज्ञा का अनुपालन करने वाली है। ऐसी स्त्री जिस व्यक्ति के पास में है, जिस मनुष्य के पास में है, ऐसा व्यक्ति पृथ्वी में रहता हुआ भी स्वर्ग के समान है, स्वर्ग के समान स्थान में रह रहा है। और तीसरी बात, बहुत ही महत्वपूर्ण बात, जो इस युग में बहुत ही प्रासंगिक है, जिसके लिए हम प्रातः से लेकर रात्रि पर्यंत कठिन से कठिन परिश्रम करते रहते हैं, ऐसा वो धन में हमारी संतुष्टि ही क्या है, हमें प्रसन्नता ला सकती है। तो वह मनुष्य जो भी परिश्रम द्वारा कमाया हुआ धन से संतुष्ट रहता है, निश्चय वह मनुष्य पृथ्वी में रहता हुआ भी स्वर्ग के समान सुख का आभास करता है, सुख को अनुभूति करता है। ये तीनों बातों में बहुत ही सुंदर है। अगर इनको हम विपरीत दिशा में देखें तो निसंदेह वह व्यक्ति स्वर्ग ही नहीं, पृथ्वी में रहता हुआ साक्षात नरक में भी वास कर सकता है। जैसे जिस व्यक्ति का पुत्र कुपुत्र हो, उसके आदेश का पालन करने वाला न हो, पिता के बताए हुए आदेश, कहे हुए आदेश के विपरीत आचरण करने वाला हो, तो ऐसा जो पुत्र होता है, ऐसे पुत्र के साथ निवास करता हुआ पृथ्वी में वो व्यक्ति साक्षात नरक में वास करता है, नरक जैसे दुखों का अनुभव करता है। आप देख सकते हैं पिता और पुत्र का आत्म संबंध होता है, और यदि पुत्र बिगड़ जाए तो पिता द्वारा संचित जितना धन है, जितना मान है, सम्मान है, वो पुत्र क्या कर देता है, नष्ट कर देता है। और यदि पुत्र बिगड़ रहा हो, पुत्र आदेश का पालन न कर रहा हो, तो पिता के मस्तिष्क में मानसिक विकृति उत्पन्न हो जाती है, वो पृथ्वी में रहता हुआ भी नरक जैसा कष्ट अनुभव करने लगता है। इसके अनुकूल ही स्त्री के विषय में भी ये बात बताई जाती है। जिस
व्यक्ति की जो स्त्री धर्मपत्नी वो परिवार का एक अभिन्न अंग होती है, जिससे पूरा परिवार चलता है। यदि वो विपरीत आचरण करने वाली हो जाए, पति की विपरीत आचरण करने वाली हो जाए, तो परिणाम वो पृथ्वी नहीं नरक जैसा प्रतीत होगा। और अंत में जो एक बहुत सुंदर बात कही है कि जितना व्यक्ति को जितना धन वो कमा रहा है उसमें प्रसन्न करना सीखे, प्रसन्न रहना सीखे और उससे आगे बढ़ने की प्रयास करता रहे, ऐसा व्यक्ति पृथ्वी में रहता हुआ भी स्वर्ग जैसे सुख का अनुभव करता है। तो आज के लिए कक्षा बस यहीं तक। कल पुनः हम आचार्य चाणक्य द्वारा रचित चाणक्य नीति के अग्रिम श्लोक को पढ़ेंगे, उसके अर्थ को समझेंगे। ओम शांति शांति शांति।